वयं कथाचतुष्टयं दृष्टवन्तः। अद्यतन कथायाः शीर्षकम् अस्ति अप्रशिखा इति। अप्रशिखा इत्यस्य व्युत्पत्तिम् अनन्तरं वयं पश्यामः। अद्यतन कथा का इति अग्रे वयं पश्यामः। सः भोजराजस्य पालनसमयः। अस्याः कथायाः आरम्भः अस्ति सः स इति अस्ति भोजराजस्य पालनसमयः। भोजराजस्य पालनसमयः। तस्मिन् समये एकदा वृद्धब्राह्मणदम्पती भोजराजस्य आस्थानम् आगत्य महाप्रभो अप्रशिखा शब्दस्य अर्थः कः इति पृष्टवन्तौ। स्वयं भोजः महापण्डितः, तथापि अप्रशिखा शब्दस्य अर्थं न ज्ञातवान्। अनन्तरं सः आस्थानकविपण्डितान् सर्वान् अपृच्छत्। प्रायः वयं सर्वे भोजराजस्य विषये जानीमः। भोजराजः यद्यपि राजा, किन्तु सः महान् कविः, ग्रन्थान् अरचयत्। तादृशः महान् भोजराजः वयं चलनचित्रेषु अपि दृष्टवन्तः। भोजराजस्य आस्थाने कालिदासः आसीत् इति विषयं वयं जानीमः। इयं कथा तत्रत्य आगच्छति। सः भोजराजस्य पालनसमयः इत्युक्ते तस्मिन् काले भोजराजः राज्यं पालयन् आसीत् इत्यर्थः। भोजराजस्य कालः। तस्मिन् समये एकदा एकस्मिन् दिने वृद्धब्राह्मणदम्पती इति द्विवचनं वृद्धब्राह्मणदम्पती भोजराजस्य आस्थानम् आगत्य महाप्रभो अप्रशिखा शब्दस्य अर्थः कः इति पृष्टवन्तौ। वृद्धदम्पती आगतवन्तौ भोजराजस्य आस्थानं। तौ पृच्छतः किमिति। हे राजन्, महाप्रभो, अप्रशिखा शब्दस्य अर्थः कः? ते अप्रशिखा इति किमर्थं पृष्टवन्तः इति अनन्तरं ज्ञायते। कथायाः अग्रे यदा गच्छामः तदा ज्ञायते। इदानीं सङ्गतिः न भवति। किमर्थम् अप्रशिखा इत्युक्ते किम् इति इदानीं न अवगम्यते, किन्तु गच्छति काले ज्ञायते। अप्रशिखा शब्दस्य अर्थः कः? तौ न जानीतः, दम्पती न जानीतः। किञ्चित् वयं रहस्य कूटपदम् इति, कोड् वर्ड् इति यद् कथयामः तद्वदस्ति अप्रशिखा इति। कः अर्थः इति ते पृष्टवन्तः। स्वयं भोजः महापण्डितः। यद्यपि भोजराजः महान् पण्डितः, तथापि अप्रशिखा शब्दस्य अर्थं सः न ज्ञातवान्। तस्य अर्थं सः न अवगतवान्। अनन्तरं सः आस्थानकविपण्डितान् सर्वान् अपृच्छत्। भोजराजस्य आस्थाने कालिदासं विहाय अन्ये अपि बहवः पण्डिताः सन्ति, वयं जानीमः। आस्थानकविपण्डिताः ये सन्ति तान् सर्वान् अपि सः अपृच्छत्। एतस्य अर्थः कः? अप्रशिखा इत्यस्य अर्थः कः इति सः पृष्टवान्। तेऽपि न जानीमः इति प्रत्युत्तरं दत्तवन्तः। भोजराजः यान् कवीन् पृष्टवान्, ते सर्वेपि अप्रशिखा इत्यस्य अर्थं वयं न जानीमः, न ज्ञातम् अस्माभिः। जानामि, जानीमः उत्तमपुरुष बहुवचनं। वयं न जानीमः इति उत्तरं दत्तवन्तः। तेषु महाकविः कालिदास एव एतत् पदं साङ्केतिकं स्यात् इति ऊहाम् अकरोत्। अनुक्षणमेव कालिदासः स्व आराध्यदेवतां कालीमातरं मनसा स्मृतवान्। तस्याः अनुग्रहेण अनुक्षणमेव कालिदासमुखात् एषः श्लोकः निर्गतः। वयं कालिदासस्य कथां जानीमः। सः कालीमातुः सेवकः आसीत् इति वयं कथां जानीमः। कालिदासः किम् अकरोत्? यदा अन्ये कवयः वयं न जानीमः इति उक्तवन्तः, तदा तेषु इत्युक्ते तेषु महाकविषु
बहुषु कविषु अपि महाकविः कालिदासः एव चिन्तितवान् किमिति एतत् पदं नाम यत् अप्रशिख कथायाः शीर्षकमेव अप्रशिख इति अस्ति एतत् पदं सांकेतिकं स्यात् किमपि संकेतं सूचयति सांकेतिकम् इत्युक्ते तत् संकेतयुक्तम् इत्यर्थः किमपि स्यात् भवेत् इति ऊहाम् अकरोत् कल्पनां कृतवान् अनुक्षणमेव कालिदासः अनुक्षणम् इत्युक्ते सपदि शीघ्रं कालिदासः स्व आराध्य देवता स्वस्य आराध्य देवता तस्य आराध्य देवता अस्ति कालीमाता आराध्य देवतां कालीमातरं मनसा स्मृतवान् सः मनसि ध्यानं कृतवान् किं स्यात् एतदिति तस्याः अनुग्रहेण तस्याः इत्युक्ते कालीमातुः इत्यर्थः अनुग्रहेण अनुक्षणमेव कालिदासमुखात् एषः श्लोकः निर्गतः यदा कालिदासः कालीमातरं मनसा स्मृतवान् तत्क्षणं तस्य मनसि अप्रशिका इति पदस्य विस्तारः तस्य किं वयं शार्ट् फार्म् इति वदामः अप्रशिका इति तस्य फुल् फार्म् इति वक्तुं शक्यते सः श्लोकः एव तस्य मुखात् निर्गतः कालिदासमुखात् एषः श्लोकः निर्गतः एषः श्लोकः नाम कः श्लोकः इति अग्रे अग्रिम एतद् मध्ये किमस्ति सः श्लोकः अनेन तव पुत्रस्य प्रसुप्तस्य वनान्तरे शिखामाक्रम्य पादेन खड्गेनाभिहतं शिरः अत्र वस्तुतः मया करणीयम् आसीत् तथापि वदामि एकत्र अंडर्लाइन कृतं चेत् इतोपि स्पष्टम् अभविष्यत् अहं कर्तुं शक्नोमि स्म एतद् न कृतम् अत्र शृण्वन्तु अनेन तव पुत्रस्य एतत् कालिदासस्य मुखात् आगतः निर्गतः श्लोकः अनेन तव पुत्रस्य प्रसुप्तस्य वनान्तरे शिखामाक्रम्य पादेन खड्गेनाभिहतं शिरः अनन्तरं कालिदासः भोजराजं प्रति इत्थम् उक्तवान् इत्थम् इत्युक्ते एवं रीत्या इत्यर्थः महाराजा तयोः एकः पुत्रः अस्ति तयोः नाम वृद्ध ब्राह्मण दम्पत्योः इत्यर्थः एकः पुत्रः अस्ति तस्य एकः स्नेहितः अपि अस्ति अत्र पश्यन्तु अनेन तव पुत्रस्य प्रसुप्तस्य वनान्तरे शिखाम् आक्रम्य पादेन खड्गेन अभिहितं शिरः अनेन तव पुत्रस्य प्रसुप्तस्य अनुष्टुप् छन्दसि अस्ति एतद् शिखामाक्रम्य पादेन खड्गेनाभिहतं शिरः अत्र एवं पादचतुष्टयं पादचतुष्टये अपि प्रथम अक्षरं यदि स्वीकरोति उदाहरणार्थम् अनेन तव पुत्रस्य अस्य पादस्य प्रथम अक्षरम् अ द्वितीयपादः प्रसुप्तस्य वनान्तरे अस्य प्रथम अक्षरं प्र तृतीयपादमस्ति शिखामाक्रम्य अस्य प्रथम अक्षरं शि चतुर्थमस्ति खड्ग ख अ प्र शि ख तद् अप्रशिखा इति अभवत् तदेव अग्रे आगच्छति सः कथां वदिष्यति तदा भवताम् इतोपि स्पष्टं भविष्यति अनन्तरं कालिदासः भोजराजं प्रति इत्थम् उक्तवान् किं वदति स कथां वदति एवमेवं अभवत् इति महाराजा तयोः एकः पुत्रः अस्ति तयोः नाम वृद्ध ब्राह्मण दंपती भोजराजस्य आस्थानम् आगत्य पृष्टवन्तौ अप्रशिका इत्यस्य कः अर्थः इति तदा कालिदासः स्वकालीमातुः अनुग्रहेण तस्य अर्थं मनसि ज्ञात्वा सः वदति तस्य विस्तारेण वदति किं वदति कथां वदति महाराजा तयोः दंपत्योः एकः पुत्रः अस्ति अस्ति इत्युक्ते आसीत् इत्येव अस्ति तस्य एकः स्नेहितः अपि अस्ति मित्रम् अस्ति तौ द्वौ नाम दंपत्योः पुत्रः तस्य स्नेहितः मित्रं तौ द्वौ
विद्यार्थं काशीं गतवन्तौ प्राचीनकाले काशीं गत्वा विद्याभ्यासं कुर्वन्ति स्म विद्यार्थं काशीं गतवन्तौ विद्यार्थं विद्यासम्पादनार्थं काशीं गतवन्तौ एतयोः पुत्रं सर्वविद्यानिपुणं दृष्ट्वा तस्य स्नेहितः ईर्ष्याद्वेषाविष्टः आसीत् द्वावपि काशीतः यदा प्रत्यागच्छतः तदा एकस्मिन् वने प्रसुप्तस्य एतयोः पुत्रस्य शिखां पादेन आक्रम्य खड्गेन शिरः खण्डितवान् तस्य स्नेहितः इति कथां वदति कः वदति कालिदासः वदति एवमेवं प्राचलत् प्रवृत्तम् तौ द्वौ अपि दम्पत्योः पुत्रः तस्य स्नेहितः विद्यार्जनार्थं काशीं गतवन्तौ दम्पत्योः पुत्रः महान् बुद्धिमान् सः सम्यक् अधीतवान् अपरः तस्य स्नेहितः न तथा सः किञ्चित् मन्दमतिः सः तथा न बुद्धिमान् अतः एतस्य विषये तस्य ईर्ष्या असूया जलस् सः किं कृतवान् एतयोः पुत्रम् एतयोः इत्युक्ते वृद्धदम्पत्योः पुत्रं सर्वविद्यानिपुणं दृष्ट्वा ये दम्पत्योः पुत्रः महाबुद्धिमान् अस्ति सर्वासु विद्यासु पारङ्गतः सः निपुणः अभवत् एक्स्पर्ट् तं दृष्ट्वा तस्य स्नेहितः ईर्ष्या द्वेषः च अयं बहु बुद्धिमान् अस्ति अहं न बुद्धिमान् अहं मन्दमतिः इति तस्य विषये तस्य ईर्ष्या अभवत् असूया अतः आसीत् द्वावपि नाम द्वावपि तौ उभावपि काशीतः यदा प्रत्यागच्छतः विद्याभ्यासं समाप्य वापस् ते गृहम् आगमनसमये आगच्छतः तदा एकस्मिन् वने किञ्चित् श्रान्ताः प्राचीनकालः ते एकस्मिन् वने स्थितवन्तः तदा सः वृद्धदम्पत्योः पुत्रः सुप्तः आसीत् शयनं कृतवान् निद्रितवान् आसीत् वने प्रसुप्तस्य एतयोः पुत्रस्य शिखा इत्युक्ते वयं यद् शिरसि जुट्टु इति वदामः केशग्रन्थिं तस्य शिखा इत्युच्यते येषां शिखाः सन्ति ते शिखिनः शिखां पादेन आक्रम्य नाम शिखां गृहीत्वा खड्गेन शिरः खण्डितवान् तस्य तथा द्वेषः आसीत् तस्य तथा ईर्ष्या आसीत् तथा असूया आसीत् अतः सः किं कृतवान् मध्ये मार्गं यदा सः निद्रितवान् आसीत् तस्य शिरच्छेदनं कृतवान् तस्य स्नेहितः शिरः खण्डितवान् इत्युक्ते कर्तितवान् इत्यर्थः सर्वविद्यानिपुणः इत्युक्ते सर्वविद्यासम्पन्नः अनन्तरं किम् अभवत् तस्मिन् क्षणे हननात् पूर्वं हननम् इत्युक्ते मरणं तस्य मर्डर् इति यद्वदामः हननात् पूर्वमेव जागृतः तस्मिन् क्षणे अकस्मात् सः जागृतः एतयोः पुत्रः इत्युक्ते दम्पत्योः पुत्रः मरणकारणं पितरं ज्ञापयितुम् इदानीम् अहं कथं मरणं प्राप्तवान् इति मम पितरौ जानीयुः किल कथञ्चित् ज्ञापयितुं श्लोकमिदं रचितवान् श्लोकमिदं रचितान् पूर्वमेव श्लोकः उक्तः पूर्वतन स्लैड् मध्ये अत्र अनेन तव पुत्रस्य प्रसुप्तस्य वनान्तरे शिखामाक्रम्य पादेन खड्गेनापि हतं शिरः इति सः महान् बुद्धिमान् सः छात्रः अतः सः श्लोकं रचितवान् आसीत् तदा किं कृतवान् सः हननात् पूर्वमेव जागृतः किञ्चित् जागृतः इत्युक्ते सः निद्रितवान् आसीत् जागरणं प्राप्य एतयोः पुत्रः दम्पत्योः पुत्रः मरणकारणं पितरं ज्ञापयितुम् अहम् एवं मरणं प्राप्तवान् इति मम पिता कथं जानाति तदर्थं सः एकं श्लोकं रचितवान् इदं श्लोकं रचितवान् कः रचितवान् दम्पत्योः पुत्रः बुद्धिमान् एतं श्लोकं तथैव सः पितरं न निवेदयिष्यति इति श्लोकस्य चतुर्णां पादानाम् आद्याक्षराणि मेलयित्वा अप्रशिखा इति पित्रे निवेदयितुम् उक्तवान् इदानीम् अहं समग्रं श्लोकम् एवमेव वदामि चेत् सः मम पितरं गत्वा न वदिष्यति
अयमेव मां हतवान् इति सः चिन्तयति। अयं तु मूढः मन्दमतिः। अतः सः किं कृतवान्, बहु बुद्धिमत्तया सः श्लोकस्य पूर्णं श्लोकं तं न उक्तवान्। श्लोकस्य चतुर्णां पादानाम् आद्याक्षराणि, एकैकपादस्यापि एकस्मिन् श्लोके 4 पादाः भवन्ति, प्रत्येकपादस्यापि प्रथम अक्षरं योजयित्वा अप्रशिका इति पित्रे निवेदयितुम् उक्तवान्। मम पितरं वदतु भवान्, अप्रशिका इति भवान् वदतु इति उक्तवान्। मन्दबुद्धिः तस्य स्नेहितः तस्य पदस्य अर्थं न ज्ञातवान्। अयं कथञ्चित् मन्दबुद्धिः आसीत्, अतः सः अप्रशिका इति अर्थस्य पदस्य अर्थं न ज्ञातवान्। पुनरपि एकवारं वदामि, हननात् पूर्वमेव जागृतः एतयोः पुत्रः मरणकारणं पितरं ज्ञापयितुं श्लोकमिदं रचितवान्। इदं दीर्घश्लोकं रचितवान्, पूर्वमेव वयं पठितवन्तः। तं श्लोकं रचितवान्, किन्तु एतं श्लोकम् एषः मम स्नेहितः गत्वा पूर्णं श्लोकं न वदिष्यति निश्चयेन इति मत्वा सः केवलम् अप्रशिका इति उक्तवान्। प्रत्येकपादस्यापि एकम् अक्षरं योजयित्वा अप्रशिका इति सः उक्तवान्। आद्याक्षराणि, श्लोकस्य चतुर्णां पादानाम् आद्याक्षराणि, आद्यं नाम प्रथम अक्षराणि मेलयित्वा योजयित्वा क्रमेण योजयित्वा अप्रशिख इति पित्रे निवेदयितु। मम पितरं वदतु भवान्, अप्रशिख इति वदतु इति। अयं मन्दबुद्धिः न ज्ञातवान्। मन्दबुद्धिः तस्य स्नेहितः। अत्र मन्दबुद्धिः इति अस्ति। मन्दबुद्धिः इत्युक्ते तस्य दम्पत्योः पुत्रस्य स्नेहितः इत्यर्थः। यद्यपि मतिः बुद्धिः एतत् सर्वं स्त्रीलिङ्गं, किन्तु मन्दा बुद्धिः यस्य सः मन्दबुद्धिः, अयम् एतत् पुल्लिङ्गपदं, स्नेहितः इत्यर्थः। यथा मन्दमतिः इति वदामः तथा बहुव्रीहिसमासः भवति। तस्य स्नेहितः तस्य पदस्य अर्थं न ज्ञातवान्। अग्रे किम् अभवत् पश्यामः। अतः सः एतयोः समीपम् आगत्य, एतयोः समीपम् इत्युक्ते वृद्धदम्पत्योः समीपम् आगत्य, भवत्पुत्रः मार्गे विषज्वरेण पीडितः अप्रशिक इति वदन् मृतः इति उक्तवान्। कथा सम्यगस्ति, परन्तु एतत् सत्यम् इति कथं निर्धारणीयम् इति भोजराजः कालिदासम् अपृच्छत्। कालिदासस्य कोपः आगतः। वस्तुतः कालिदासः एतत् सर्वं विवरणं कुर्वन् अस्ति। दम्पती यदा आगतवन्तौ, पृष्टवन्तः, अन्ये कवयः तस्य उत्तरं वक्तुं न शक्तवन्तः, तदा कालिदासः स्वस्य आराध्यदेवतां कालीं मनसा स्मृतवान्। तदा सः किं प्राचलत् इति सः ज्ञातवान्, तं श्लोकम् उक्तवान्, तदा कथाम् उक्तवान्। अतः सः एतयोः समीपम् आगत्य, सः इत्युक्ते मन्दमतिः, किम् उक्तवान्, दम्पत्योः समीपे, तन्नाम यः मृतः, यं मारितवान् स्नेहितं, तस्य पित्रोः समीपम् आगत्य, भवत्पुत्रः, भवतोः पुत्रः मार्गे आगमनसमये विषज्वरेण पीडितः इत्युक्ते असत्यम् उक्तवान्। वस्तुतः एषः तं मारितवान्, सः ईर्ष्या असूयया द्वेषेण तं मारितवान्, किन्तु एषः असत्यं वदति। विषज्वरेण पीडितः अप्रशिका इति वदन् सः मरणसमये किं वदति स्म, अप्रशिका इति वदन् मृतः इति उक्तवान् इति एतावत् पर्यन्तं कालिदासेन उक्तम्। अनन्तरं राजा वदति, अत्र कथा सम्यक् अस्ति, भवता उक्ता कथा सम्यक् अस्ति, समीचीना अस्ति, परन्तु एतत् सत्यम् इति कथं निर्धारणीयम्? इदानीं भवता उक्ता कथा एवमेव सत्यं वा, एवम् अस्ति वा, एवं नास्ति वा, अथवा अन्यथा अस्ति वा, कथं निर्णयः, कः निश्चयः, किं प्रमाणं, प्रूफ् किं, तत्र एविडेन्स् किमपि आवश्यकं खलु। कथं निर्धारणीयम् इत्युक्ते कथं निर्णेतव्यम् इति भोजराजः कालिदासम् अपृच्छत्। नाम किञ्चित् सन्देहः एव, एवम् अस्ति वा न वा, कः जानाति, कालिदासं पृष्टवान्। कालिदासस्य कोपः आगतः। अहम् एवम् उक्तवान्, तथापि राजा नाङ्गीकरोति इति कालिदासस्य किञ्चित् तत्र कोपः आगतः।
समीपम् इत्युक्ते निकटम् इति कठिनपदस्य अर्थः लिखितः अस्ति। समीपे इत्युक्ते समीपम् आगत्य इत्यस्य अर्थः। अनुक्षणमेव कालिदासः कालीमातरं ध्यातवान्। पुनरपि सः पृष्टवान् खलु भोजराजा, कथम् एतत् सत्यं वा असत्यं वा कथम् अङ्गीकरणीयम् अस्माभिः इति। सः पुनः अनुक्षणं सपदि शीघ्रं कालिदासः कालीमातरं ध्यातवान्। ध्यातवान् इत्युक्ते ध्यानं कृतवान्, मनसि ध्यानं कृतवान्। तस्याः अनुग्रहेण मेधाविनः तयोः दम्पत्योः पुत्रस्य शिरः कबन्धं च राजसभां प्रविष्टे सर्वे आश्चर्येण पश्यन्ति स्म। क्षणे एव कबन्धे शिरः लग्नम् आसीत्। स च तयोः पुत्रः निद्रातः जागृत इव उत्थाय अप्रशिका अप्रशिका इत्युक्तवान्। पुनः पठामः। यदा कालिदासः पुनरपि कालीमातरं ध्यातवान्, यावत् भोजराजस्य किं सन्देहः न अपगतः, स न अनुमतवान्, कथं निर्णेतव्यम् एतत् सत्यं वा इति पृष्टवान्। तदा कालिदासः पुनश्च कालीमातरं मनसि ध्यात्वा तस्याः अनुग्रहेण, कालीमातुः आशीर्वादेन अनुग्रहेण मेधाविनः तयोः दम्पत्योः, अत्र मेधावी मेधावी इत्युक्ते बुद्धिमान्, मेधाविनः इत्युक्ते दम्पत्योः पुत्रः यः अस्ति तस्य विशेषणं। मेधाविनः, मेधा इत्युक्ते बुद्धिशक्तिः। मेधाविनः तयोः दम्पत्योः पुत्रस्य शिरः कबन्धं च, पूर्वं सः तस्य शिरः कर्तितवान् खलु, मध्ये मार्गे वनान्तरे यदा सुप्तवान् कर्तितवान्, तस्य शिरः कबन्धं च राजसभां प्रविष्टे। यावत् कालिदासः कालीमातरं मनसा ध्यातवान् तावता तस्य शिरः, शिरोभागः, शरीरभागः स्वयं राजसभाम् आगतवन्तौ। राजसभां प्रविष्टे इति द्विवचनमस्ति, पश्यन्तु। प्रविष्टे किमर्थम् इत्युक्ते शिरः कबन्धं च उभयमपि आगतम्। सर्वे तत्र ये राज आस्थाने मिलितवन्तः आसन् सर्वे आश्चर्येण पश्यन्ति स्म। क्षणे एव कबन्धे शिरः लग्नम् आसीत्, द्वयं युक्तम् अभवत्। कर्तितं यदासीत् पृथक् आगतम्, अनुक्षणं तद् योजितम् अभवत्। स च तयोः पुत्रः, तदा पुत्रः निद्रातः जागृतः इव उत्थाय, एतत् सर्वं कालीमातुः अनुग्रहः। निद्रातः जागृतः इव, इदानीं निद्रां कृतवान् आसीत्, उत्थितवान् इव उत्थाय अप्रशिका अप्रशिका इति उक्तवान्। पूर्वमेव आगतम्, अस्याः कथायाः शीर्षकमेव अप्रशिका इति अस्ति, उक्तवान्। तदा भोजः तम् अप्रशिका इत्युक्ते किमिति पृष्टवान्। अप्रशिका नाम किम् इत्युक्ते तन्नाम किम् इति पृष्टवान्। स च, यतः भोजः अपि न ज्ञातवान्, अत्र वयम् इदानीं श्लोकं दृष्टवन्तः, चतुर्णां पादानाम् आद्यक्षराणि इति सर्वम् अस्माभिः ज्ञातं, किन्तु भोजः न ज्ञातवान्, यद्यपि सः महान् पण्डितः। अप्रशिका इत्युक्ते किमिति पृष्टवान्। स च कालिदासोक्तप्रकारेण समाधानं दत्तवान्। कथं? तदा सभासदः आश्चर्यचकिताः आसन्। तत्र सभायां ये मिलितवन्तः ते सर्वे चकिताः, आश्चर्येण दृष्टवन्तः। कालिदासस्य अनुग्रहेण आवयोः पुत्रः जीवितः इति वृद्धदम्पती कालिदासस्य बहुधा प्रशंसां कृत्वा स्वगृहं पुत्रेण सह गतवन्तौ। पश्यन्तु कालिदासस्य सामर्थ्यं कीदृशम् इति। एवम् अत्र एषा कथा अत्र समाप्ता। तदा भोजः अप्रशिका इत्युक्ते किमिति पृष्टवान् खलु, तदा एतत् वस्तुतः पूर्वमेव उक्तमस्ति, प्रत्येकपादस्य आद्यक्षरम् अनेन इति अस्ति, तत्सर्वं योजयित्वा अप्रशिका इति अभवत्। अतः अत्र स च
कालिदासोक्त प्रकारेण कालिदासः कथाम् उक्तवान् खलु एतयोः पुत्रः अस्ति तस्य एकः स्नेहितः अस्ति तौ विद्यार्थं काशीं गतवन्तौ तत्र एतयोः दम्पती पुत्रः महान् बुद्धिवान् परन्तु अयं मन्दमतिः तस्य असूयया ईर्ष्यया द्वेषेण सह प्रत्यागमनसमये निद्रासमये तं मारितवान् एतत् सर्वं कथाम् उक्तवान् आसीत् किन्तु भोजस्य समाधानं नासीत् सः न विश्वासः न आसीत् तत् कथमिति पृष्टे सति पुनः कालीमातुः अनुग्रहेण सः ध्यानं कृत्वा पुनः कबन्धः शिरः च आगतं पुनः तद् युक्तम् अभवत् सः पुत्रः जीवितः इत्यतः वृद्धदम्पत्योः अत्यानन्दः अभवत् सर्वे सभासदः अपि आश्चर्यचकिताः कालिदासस्य अनुग्रहेण आवयोः पुत्रः जीवितः इति वृद्धदम्पती कालिदासस्य बहुधा प्रशंसां कृत्वा बहुधा इत्युक्ते बहुप्रकारेण इत्यर्थः विविधप्रकारेण विभिन्नरीत्या प्रशंसां कृत्वा स्वगृहं पुत्रेण सह गतवन्तौ पुत्रं नीतवन्तौ इति अत्र कथा समाप्ता पश्यन्तु कालिदासस्य सामर्थ्यं कीदृशम् इति अतः संस्कृतवाङ्मये कालिदासस्य भवन्तः सर्वे श्रुतवन्तः स्युः कालिदासः अत्यन्तं श्रेष्ठकविः इति पुरा अत्र एकः श्लोकः अत्र नास्ति मया स्लैड् मध्ये न लिखितं केवलं सन्दर्भवशात् वदामि पुरा कवीनां गणना प्रसङ्गे कनिष्ठिकाधिष्ठित कालिदास अद्यापि तत्तुल्य कवेरभावात् अनामिका सार्थवती बभूव इति एकः श्लोकः अस्ति पुरा कदाचित् प्रायः बहवः जानीयुः गणना प्रसङ्गे कवयः महान्तः कवयः के सन्ति इति यदा एवं गणयितुम् आरब्धवन्तः के सन्ति 1 2 3 इति यथा एवं गणयन्ति कालिदासः इति प्रथमं कालिदासः अनन्तरं कवीनां नाम एव न लब्धम् अत एव द्वितीय अङ्गुल्याः अनामिका इति नाम अभवत् अनामिका इत्युक्ते नाम यस्य नास्ति तद् अनामिका इति अतः अस्याः अङ्गुल्याः अनामिका इति पुराकवीनां गणना प्रसङ्गे कनिष्ठिकाधिष्ठित कालिदास कनिष्ठिका कालिदास इति अभवत् अनन्तरम् अद्यापि अधुनापि इदानीमपि तत्तुल्य कवेरभावात् तत्तुल्य इत्युक्ते तत्समान कवेः अभावात् अनामिका सार्थवती बभूव अनामिका एषा अङ्गुली सार्थकं जाता इति एषः प्रसिद्धः श्लोकः तन्नाम कालिदासस्य सामर्थ्यं तावद् आसीत् इति तदर्थम् अत्र पश्यन्तु कालिदासस्य सामर्थ्यं कीदृशमिति सः कालिदेव्याः अनुग्रहेण वृद्धदम्पत्योः पुत्रमेव जीवनं यथा कृतवान् यद्यपि सः मृतः आसीत् अतः कालिदासस्य सामर्थ्यं पश्यन्तु कथमस्ति इति अस्याः कथायाः इति इयं कथा अद्य अत्र समाप्ता अग्रिमकथां वयम् अग्रिमकक्षायां पश्यामः इदानीं किमपि प्रष्टव्यमस्ति चेत् वयं प्रष्टुं शक्नुमः जयराम महोदयः एकं प्रश्नं पृष्टवान् मन्दबुद्धिः इत्यस्य स्त्रीलिङ्गरूपं मन्दबुद्धि भू इति न महोदय तद् किञ्चित् अत्र दोषः अभवत् भवतः लेखने ब इति अल्पप्राण अस्ति मन्दबुद्धिः इति अस्ति वा स्त्रीलिङ्गरूपम् इति आम् भवितुम् अर्हति यतः केवलं बुद्धिः इति वदामः अथवा मतिः इति वदामः तद् स्त्रीलिङ्गमेव किन्तु मन्दमतिः अयं पुल्लिङ्गे अपि भवति मन्दमतिः मन्दमती मन्दमतयः एतत् बहुर्वीः समासः यदा भवति तदा अतः सन्दर्भानुसारं तत्र अर्थः गृहीतव्यः इति कोऽपि किमपि प्रष्टव्यमस्ति चेत् कृपया पृच्छन्तु नमस्ते महोदय नमस्ते मम प्रश्न वसुन्धरा वसुन्धरा
ह्यस्तन पाठे अस्ति, हा शर्मिष्ठा पाठे हा अत्र प्राप इति एकं प्राप शब्दम् तद् आसीत्, वस्तुतः प्राप। पूर्वम् अन्यकथायामपि आगतमासीत्। हा तस्य रूपं किम् इति अहं प्राप न जानामि। इत्युक्ते प्राप्तवान् अथवा प्राप्तवती। यतः इदानीं तिङन्तप्रयोगः चेत् स्त्रीलिङ्गं पुल्लिङ्गं समानं, प्राप्तवान् अथवा प्राप्तवती उभयमपि भवति। प्र आप प्राप, प्र इति उपसर्गः। तत् पदं आप किं रूपे अस्ति अत्र, आप प्राप इत्युक्ते? प्राप प्रापतुः प्रापुः, लिट्लकारः। लिट्लकार। हा अस्तु अस्तु। प्राप तद् आपुर्व्याप्तव् इति धातुः। यथा इदानीं वयं प्राप्नोति इति वदामः खलु, प्राप्नोति आम् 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 आम्। प्राप्नोति अथवा आप्नोति, समानपदम् इत्युक्ते समानक्रियापदं। प्र इति उपसर्गात् प्र आप्नोति प्राप्नोति सवर्णदीर्घसन्धिः। तत्र प्राप इति पूर्वतनकथायामपि आगतं। कुत्र तद् सः चोरस्य आसीत्, राजभवने सः चोरम् आगतान्, उपरि आम् आम् प्राप इति आगतं। तद् प्राप तत् क्रियापदं, क्रियापदम्। अस्तु महोदय, अस्तु महोदय। अन्यदेक अस्ति, निरासयति। निरासयति निरासयति इत्युक्ते निवारयति, परिहरति। ह्यस्तनकथायाम् आसीत् खलु, आम् महोदय। तत्र मया कठिनपदार्थे लिखितमपि आसीत्, निवारयति, तस्य समाधानं किमपि आसीत् तत्र, तदासीत्। धातु किं महोदय अत्र? आस निरासयति आस एव, आस तद् निर् इति उपसर्गः। आसयति। एतत् निजन्तं वा? आम् निरासयति। निरासयति, सत्यं निजन्तमेव भवति। अन्यथा आस्ते आसाते आसते, आस उपवेशने। अस्तु अस्तु महोदय। तद् निर् इति उपसर्गः, निर् आस, निरास। हा अस्तु, प्रायः जयराम महोदयः लैन् मध्ये नागत इति मन्ये। ह्यः एकः प्रश्नः आसीत्, अहं चिन्तयामि जयराम महोदयस्य इति मम स्मरणम्। अस्तु नमस्कारः। नमस्ते महोदय। सखीशत इति किल भवता पृष्टवान् आसीत् भवता? सखीशत परिवृता इति ह्यस्तनकथायां शर्मिष्ठा। भवान् पृष्टवान् वा अन्यः पृष्टवान्, अहं न स्मरामि। वदतु। तत्र सखीनां शतं सखीशतं, यथा इदानीं जनानां शतं जनशतं, पुरुषाणां शतं षष्टि तत्पुरुषसमासः भवति, तथा सखीनां शतं सखीशतं, सखीशतेन परिवृता सखीशत परिवृता इति पदविभागः। अवगतं मया। अस्यां कथायां मम एकः प्रश्नः अस्ति। एतस्मिन् वाक्ये तस्याः अनुग्रहेण मेधाविनः तयोः दम्पत्योः पुत्रस्य एट्सेट्रा एट्सेट्रा। वस्तुतः पुत्रस्य तस्य विशेषणः अस्ति मेधाविनः एव। आमां, तद् वस्तुतः मेधाविनः पुत्रस्य इति तत्र अन्वयः। षष्ठी विभक्ति। आमां, मेधावी मेधाविन् शब्दः, नकारान्त पुल्लिङ्गः। मेधावी मेधाविनौ मेधाविनः इति तद् पुत्रस्य इत्यस्य विशेषणं। परन्तु तत्र वाक्ये पण्डितैः तथा लिखितं, तत्र तत् समीपे एव अस्ति चेत् अस्माकम् इतोपि स्पष्टं भवति। मेधाविनः पुत्रस्य इति तत्र मध्ये दम्पत्योः इति पदमागतम्। सो तत्र तु अन्वयार्थं यदि वयं लिखामः तर्हि वयं लिखामः तस्याः अनुग्रहेण तयोः दम्पत्योः मेधाविनः पुत्रस्य इति, मेधाविनः पुत्रस्य इति। अस्तु। आमाम्। तद् संस्कृते कुत्रचिदपि चलति, कुत्रचित् सामान्यतः कथञ्चिदपि अर्थः सङ्गच्छते। एवकारः कुत्रचित् तथा जनयति, अन्यथा वयं कथञ्चिदपि तत्र सङ्गतिं कल्पयितुं शक्नुमः। अतः सर्वदापि अहम् अत्र अस्मिन् सन्दर्भे वदामि। उदाहरणार्थम् इदानीम् एकं वाक्यम् अस्ति चिन्त्यताम्, तत्र दीर्घं वाक्यं भवति, कर्ता कर्म क्रिया।
तत् त्रयं प्रथमं ज्ञातव्यं। किं क्रियापदमस्ति, क्रियापदे सति तत्र कश्चन कर्ता भवेदेव। करोति, कः करोति, रामः करोति। किं करोति, कार्यं करोति। कर्ता कर्म क्रिया त्रयमेव भवति। अन्यत् सर्वमपि कर्तुः विशेषणं, कर्मणः विशेषणम् अथवा क्रियाविशेषणम् एतावदेव सम्भवति। सामान्यतः कथं भवति, बहुनां भ्रमः कथं भवति इत्युक्ते कर्मणि प्रयोगसमये सर्वत्र परिवर्तयितुं गच्छन्ति। सर्वत्र परिवर्तनं न करणीयं। कर्ता किम् अस्ति, कर्म किम् अस्ति, क्रिया किम् अस्ति इति वयं जानीमः चेत् वयं सेफ्। तदा वयं कुत्रापि दोषं न कुर्मः। आमा मया तु मया संशय आसीत्। एतत् जनरल् विषयम् उक्तवती तत्र तत्र मेधाविनः तु बहुवचनम् एकवचनं सोरि प्रथमा एकवचनमपि अस्ति तो अस्ति, परन्तु तदेव महोदय, तद् मेधाविनः पुत्रस्य इति तद्। आमाम् तद् सन्दर्भानुसारमेव अस्माभिः अवगन्तव्यम्। अपि च मन्दबुद्धिः तस्य पदस्य स्त्रीलिङ्गरूपम् अस्ति। मन्दबुद्धि दीर्घम् अस्ति वा अथवा मन्दबुद्धिः एव अस्ति? न, मन्दबुद्धिः एव। पुल्लिङ्गं च स्त्रीलिङ्गं समानं। यथा इदानीं पश्यतु, मंदा मतिः अथवा बुद्धिः। मतिः यस्य सः, सा मन्दबुद्धिः। अथवा यस्याः सा, सापि मन्दबुद्धिः एव। अतः तत्र एतत् बुद्ध्याः इति न करणीयं। यतः तत् बहुर्वीः, अन्यपदार्थप्रधानः बहुर्वीः समासः। इदानीं मन्दबुद्धिः इत्यत्र मन्दबुद्धिपदस्य मन्दापि अर्थः न, बुद्धिः अपि अर्थः न, अन्य कश्चन व्यक्तिः काचित्। सो अन्यपदार्थप्रधानः बहुर्वीः समासः। यदि तत्पदं नपुंसकलिङ्गे अस्ति चेत् तत् मन्दबुद्धि विसर्ग नास्ति वा? न, तदापि तथैव भवति। मन्दः बुद्धिः यस्य तत्। यस्य इत्युक्ते तत्र इदानीं यस्य मित्रस्य इति वक्तुं शक्यते। यतः अस्माकं नपुंसकलिङ्गपदानि न्यूनानि लभ्यन्ते। अस्तु अस्तु। मित्रं यस्य तत्। मन्दा बुद्धिः यस्य तत्, सः मन्दबुद्धिः। संस्कृतभाषा तु अति मनोहरं भाषा। अस्तु, अत एव तत्र सौन्दर्यम् अधिकं भवति। अस्तु, अन्यः कोऽपि अस्ति वा? अपि च ह्यः तत्र कः पृष्टवान् न जानामि, अहम् अद्य तद् परिष्कर्तुं विस्मृतवती स्लैड् मध्ये। आशीः इति तत्र दोषः अस्ति, मूले दोषः अस्ति, तत् समीकरणीयम्। आशीः, आशिषौ, आशिषः, आशिषम्, आशिषौ, आशिषः इत्येव तत्र आशिषं दत्त्वा इति भवितव्यं तत्र। अहमेव पृष्टवान्। भवानेव पृष्टवान् वा? आम्, तत्र मूले दोषः आसीत्, तत् किञ्चित् अस्माभिः सम्यक् करणीयम्। आशी शब्दः मुद्रणदोषः वा अथवा किम् अभवत् अहं न जानामि। अस्तु, अन्यः कोऽपि प्रश्नः अस्ति वा? एकः प्रश्नः अस्ति। अत्र कृष्णमोहन किमपि मम सन्देहाः सन्ति इति लिखितवान्। कृष्णमोहन इति न जानामि। वदतु महोदय। मम एकः प्रश्नः अस्ति। इट् इस् रिटन् हियर् दट् अतः सः एतयोः समीप आगत्य भवत्पुत्रः मार्गे विषज्वरेण पीडितः अप्रशिखः इति वदन् मृत इति उक्तवान्। Why does he say विषज्वरेण पीडितः here when he knows that he was actually killed by cutting his head? न, सः
इदानीं चोरः अहं चौर्यं कृतवान् इति कथं वक्तुं शक्नोति? भवतः पुत्रम् अहमेव मारितवान् इति सः कथं वदति? एतं पोलीस् स्टेशन् नयन्ति। अतः सः किमपि एकं व्याजम् उक्तवान्, असत्यम् उक्तवान्। भवतः पुत्रः मृतः अस्ति, विषज्वरेण पीडितः मृतः इति सः अवदत्। किमपि एकं कारणं वक्तव्यम् आसीत्, सः उक्तवान्। Okay, so this is said by the friend. आम् Okay, okay. Now I आम् understand. I thought that all this has been found out by Kalidas. न, So by वस्तुतः विषज्वरः न, एष एव मारितवान् तं। right. किन्तु मरणसमये सः अप्रशिका इति उक्तवान्। तदेकं सः उक्तवान् यतः सः मन्दमतिः। यदि बुद्धिमान् सः तदपि सः न वदति स्म, सः मन्दमतिः। Understood. Thank you very much. नमस्ते महोदय। अन्यः? नमस्ते भगिनी। नमस्ते। क्लास् रेकार्डिङ्ग् प्रेषयति वा? प्रथमपाठ आरम्भस्य सत्यं, तदत्र किञ्चित् क्लास् वैस् नाम इदानीं फस्ट् क्लास् इदानीं प्रायः अद्य षष्ठ क्लास्, अद्य षष्ठमं 6th क्लास्, तद् क्लास् ते अप्लोड् करिष्यन्ति। एतत् कथायाम् अप्रशिक् इत्युक्ते आक्चुअल् मीनिङ्ग् न भगिनि, इदानीम् अप्रशिका इत्यस्य मीनिङ्ग् वयं वक्तुं न शक्नुमः। यथा एकैकपादस्यापि एकैक अक्षरम् अस्ति तत्र, योजयित्वा अप्रशिका इति। यथा इदानीम् आधुनिककालेऽपि किम् अस्माकं पोलीस् अथवा किम् एतद् विभागे कोड् वर्ड् इति भवति। तस्य कोड् वर्ड् कः अवगच्छति? ते एव अवगच्छन्ति। एतद् कोड् वर्ड् इति, तथा कूटपदम् इति, तस्य अर्थं यतः एकैकपादस्य एकैकम् अक्षरं तद्। ओके ओके, अस्तु भगिनि। निर्धारण्यम् इत्युक्ते प्रूव् वा? साक्षी? कथं? न साक्षी न, कथं निर्णेतव्यं, कथम् अत्र निर्णयः? इदानीं भवान् एतां कथां वदन् अस्ति, भोजराजः कालिदासं वदति, एतत् सर्वं कथां वदति भवान्, एतत् सत्यं वा न वा? कथं निर्णयः? कथं वयं, किं प्रमाणं, किं प्रूफ्, एविडेन्स् किम्? अत्र साक्षी किम् अस्ति? ओके, प्रूफ् वा साक्षी। अस्तु भगिनि। कबन्धम् इत्युक्ते शोल्डर्। कबन्ध इत्युक्ते शोल्डर् इति न, समग्रभागः। इदानीं यदि कण्ठं कर्तयति, कण्ठभागं कर्तयति, शिरभागः एकः, अधोभागः एकः, तद् पृथक् जातम्। इदानीं तद्वयं युक्तं भवति। ओके ओके। शिखा इत्युक्ते भगिनि? शिखा इत्युक्ते जुट्टु। एते अर्चकाः अत्र शिखां कुर्वन्ति खलु, उपनयनसमये अपि किञ्चित् तत्र शिखां कृत्वा अस्माकं सम्प्रदायः अस्ति खलु, तद् शिखा। अस्तु भगिनि, अस्तु, धन्यवादः भगिनि। नमो नमः भगिनि, श्रूयते वा? श्रूयते, कृष्णमोहन महोदय। भगिनि, पुत्रस्य शिखां पादेन आक्रम्य, पादेन इत्युक्ते किं? वस्तुतः सर्वदा वयं तु शिखां हस्तेन गृह्णीमः, सः तु अत्र वाक्ये अस्ति पादेन इति। प्रायः सः पादेन कृत्वा हस्तेन खड्गं गृहीत्वा मारितवान् स्यात् इति ऊहा करणीया। ओके। वयं तु न दृष्टवन्तः, यतः तस्य हस्ते खड्गः अस्ति। अपि च सः सुप्तवान् अस्ति, सः सुप्तवान् आसीत्, निद्रितवान् आसीत्। पादं स्थापयित्वा कर्तितवान् इति चिन्तनीयम्, इति ऊहनीयम्। अन्य सभासदः सकारान्तपदम् अस्ति वा? सभासदः सर्वे सभासत् तकारान्तपदम्। आम्, सत् सदौ सदः। ओके, सभासदः तकारान्तपदम्। ओके, सत्यम्। ओके, धन्यवादः भगिनि। धन्यवादः। मया हस्तः उन्नीतं, परन्तु भगिनी न दृष्टं वा? न अहं सर्वं समाप्य अन्ते एव पृच्छामि, अन्यथा एकः फ्लो गच्छति कथायाः मध्ये,
अतः न इदानीमेव मया नीतं। न तत्र सा अन्म्यूट् सा करोति, अत्र अहं कुर्वती नास्मि तद्। अत्र ओके किञ्चित् मम टेक्निकल् प्राब्लम् भवति। अहं साफ्ट्वेर् इंजिनियर् नास्मि, अहं तु अहं किञ्चित् परन्तु भगिनी स्वयमेव अन्म्यूट् कर्तुं न शक्नोमि। तत्र तत्र कुर्वन्ति। हा महोदय, भवतः प्रश्नः आसीत् वा महोदय? न कोऽपि अन्म्यूट् न कृतवान् अतः। ओ तद् मया न ज्ञातम्, अहं अहं न करोमि तद्। तत् मम कार्यं न, सा तत्र एक भगिनी करिष्यति। तत् प्रायः किमपि जातं स्यात्। प्लीस् अन्म्यूट् मी। अन्य कोऽपि प्रश्नः अस्ति वा? न, समाप्तं। धन्यवादः। कृष्णमोहन महोदय, भवान् कुतः? भवतः बेङ्गलूरुतः। बेङ्गलूरुतः वा? कन्नडं वा? कन्नड न, अहं मलयाळी एव। ओहो, अस्तु अस्तु, चिन्ता नास्ति, वयं तु संस्कृतेन भाषामहे। अस्तु, अन्य कोऽपि प्रश्नः अस्ति वा? मम एक लघु प्रश्नः अस्ति महोदय। एतत् कालिदासः एतत् श्लोकं वदति किल, तस्य इति अनेन इत्युक्ते तत् आरम्भं करोति, अनेन इत्युक्ते बै हिम्। आम्, अनेन इत्युक्ते बै हिम्, अनेन। अस्तु अस्तु अस्तु, अन्य कोऽपि अस्ति वा प्रश्नः? अनेन अत्र तु अनेन स्नेहितेन एव। अनेन, आमाम्, अनेन इति विशेषणमस्ति तत्र। आम्, इत्युक्ते यदि कर्तरि वक्तव्यम् अयम् इत्यर्थः, अयम्। अनेन इति कर्मणि, कर्मणि प्रयोगः। अयं स्नेहितेन एव अस्मिन् पद्ये, अस्मिन् श्लोके। आमाम्, अस्ति वा अन्य कोऽपि प्रश्नः अस्ति वा? महोदय नमस्कार। ಇದು आशीर्भिः करेक्ट् अल्वा? आशीस् शब्द सत्यं महोदय, तत्र कश्चन दोषः अस्ति। अहं तथैव टैप् कृतम् अभवत्। आशीषि, आशीः, आशिषौ, आशिषः, आशिषम्, आशिषौ, आशिषः इत्युक्त, अतः आशिषं दत्त्वा इति तत्र भवितव्यम्। तं शिष्यम् आशीर्भिः अनुगृह्य वत्सात्। तत्र वाक्यम् आशिषं दत्त्वा इति आसीत् खलु? आशीर्भिः अनुगृह्य अस्ति किल इति अस्ति वा? आशीर्भिः बहुवचनं भवति किल, गुरु आशीर्वादानि। आमाम्, आशीर्भिः इति तृतीया बहुवचनम् आशीर्भिः एव। आशिषा, आशीर्भ्याम्, आशीर्भिः। परन्तु तत्र वाक्ये आशीः दत्त्वा प्रेषितवान् इति किमपि वाक्यम् आसीत्। अहं तदेकं परिष्कृत्य अनन्तरं दास्यामि। सुषमा, बेंगळूरा? हेलो, नमस्ते। नमस्ते। दंपति, व्हाट इज द मेन वर्ड फॉर दंपति? दंपति इत्युक्ते, भवत्याः मातृभाषा का? मराठी वा? दंपति इत्युक्ते हस्बैंड एंड वाइफ इत्यर्थः। नो, दैट आई नो, बट व्हाट इज द मेन प्रातिपदिक ऑफ दंपति? तत्र एवमस्ति, जाया दंपति ओनली इज दिस। दंपति इत्युक्ते पतिः पत्नी इत्यर्थः। नो, मीनिंग आई नो, but I don't know what is the main word. It is दीर्घ इकारान्त पुल्लिंगी शब्द or नपुंसकलिंगी or स्त्रीलिंगी? न तदेव अहं वक्तुम् उद्युक्ता। तत्र एवमस्ति, जाया च पतिश्च दंपती इति भवति। जाया इत्युक्ते पत्नी, पतिः इत्युक्ते पतिः, जाया च पतिः च दंपती इति भवति। जाया इत्यस्य दम् इति आदेशः दंपती इति भवति। एतद् द्वौ स्तः खलु, जनद्वयम् इत्यतः दंपती इति दीर्घः, दंपतिः इति न। यथा भगिनी अत्र श्रूयते, पतिः पतिः पतयः, द्विवचनम् इत्यतः उभौ जनौ स्तः खलु, अतः दंपती इति दीर्घः वक्तव्यः।
And अवगतम्? if we want to say about of Dampati, then what we can use? किमिति भवती Of. यावत् शक्यं संस्कृतेन वदतु, नो चेत् भवत्या संस्कृताभ्यासः न भवति। न यावत् वयं जले निमज्जनं न कुर्मः तावत् स्विम्मिङ्ग् अभ्यासः न भवति। भवती दोषं वदति चेदपि चिन्ता नास्ति, संस्कृतेन वदतु। तस्य षष्ठी विभक्तिः का भवति? दम्पती दम्पत्योः इति यतः दम्पत्योः। एतद् द्विवचनम् इति कारणतः दम्पती शब्दः द्विवचने एव प्रयोक्तव्यं, यतः जनद्वयम् अस्ति तत्र, पतिपत्नी। अच्छा। So दम्पती यथा इदानीम् एकैकपदं तथैव नित्यबहुवचनं चेत् किमपि पदम् अकस्मात् नित्यबहुवचनं चेत् सप्तविभक्तिषु केवलं 7 रूपाणि भवन्ति, 21 रूपाणि न भवन्ति। कारणं केवलं बहुवचने 7 रूपाणि भवन्ति। तथैव दम्पती इति द्विवचनमिति कारणतः एकवचने बहुवचने न भवति, केवलं द्विवचने 7 रूपाणि भवन्ति। सर्वे रूपाणि पति शब्दस्य एव। प्रथमा विभक्तिः, द्वितीया विभक्तिः, तृतीया विभक्तिः, दम्पतीभ्यां, दम्पत्योः, यतः उभौ स्तः। पाप पतिपत्नी किमर्थं वयं पृथक् कुर्मः, तौ मिलित्वा एव तिष्ठताम्। भगिनी तत्र तु दम्पतिभ्यां ह्रस्वस्वर अस्ति, दम्पतीभ्यां न, दम्पतिभ्याम् एवं तत्र द्विवचनमेव प्रयोक्तव्यम्। अन्यच्च ऊहा शब्दस्य अर्थः किं? लिङ्गं कल्पना, स्त्रीलिङ्गं माला एव। आम् ऊहा। कन्नडभाषायामपि ऊहे इति अस्ति, तत् ऊहा इति संस्कृते अस्ति। धन्यवादः। अन्यत् किमपि अस्ति वा? समापयामः। भगिनी अहं यावत् शक्यं भवतां सन्देहान् परिहर्तुं प्रयत्नं करोमि मम ज्ञानानुसारं। न कोऽपि नोबडी इस् पर्फेक्ट् इति जगति। यदि न जानामि अहं पुनः ज्ञात्वा वदिष्यामि। उच्यताम्। नमो नमः भगिनी। स्नेहा। महोदय, अनेन तव पुत्रस्य वनान्तरे इति श्लोकं दत्तमस्ति न, तत् पूर्वतन स्लैड्स् दर्शयितुं शक्यं वा? कारणम् अहम् अन्तर्जाले समस्या कारणे किञ्चित् विलम्बेन जायिन् कृतवती। न एवं कुर्मः भगिनी, एतद् अपलोड् करिष्यते, अपलोड् कुर्वन्ति एतद् फुल् चलति महोदय, चलति तदा भवती पश्यतु तत्र। आमां चलति महोदय, धन्यवादः। अस्तु भगिनी। महोदय, एकः प्रश्नः अस्ति। तत्र अनेन तव पुत्रस्य प्रसुप्तस्य वनान्तरे शिखामाक्रम्य पादेन खड्गेन अभिहतं शिरः। शिखामाक्रम्य इत्युक्ते आक्रम्य पदस्य विवरणं। आक्रम्य इत्युक्ते आक्रमणं, यथा वयम् आङ्ग्लभाषायाम् अटैक् इति वदामः खलु, गृहीत्वा इत्यर्थः। तत्र तावदेव, शिखां गृहीत्वा इति पादेन सः शिखां दृढं गृहीतवान्। यथा सः न उत्तिष्ठेत्, सः उत्तिष्ठति चेत् पुनः प्रतिप्रहरति चेत् सः तु सुप्तवान् अस्ति। सः आक्रम्य इत्युक्ते आक्रमणं कृत्वा एव वा? आक्रमणपदादेव तद् आक्रम्य इति, आक्रमति। किमित्युक्ते आक्रम्य लेप् अस्ति, ल्यबन्तं उपसर्गः। उपसर्गः धातुः भगिनी क्रम प्लस् क्रम। अस्तु, धन्यवादः महोदय एकः प्रश्नः आसीत्। बहुदिनातः एकं प्रश्नम् आसीत्। भवती नित्यबहुवचनमिति वदति किल, तत्र मया स्मृता। दारा इति कथायाः बहिः अस्ति एतत्। दारा इति शब्दम् अस्ति किल, एतत् पत्नीं रेफर् करोति। दारा
दारा अपि नित्यबहुवचनं किन्तु पत्नीम् एकपत्नीमेव तत् व्यवह्रियते तद् तत् संस्कृतस्य तथा किमर्थमिति वैशिष्ट्यम् अस्ति। किं कुर्मः इदानीम् उदाहरणार्थं कलत्रम् इति अस्ति। कलत्रम् इत्यस्यपि पत्नी इत्येव, परन्तु कलत्रं नपुंसकलिङ्गम् अस्ति। नपुंसके सति कथं पत्नी स्यात् इति प्रश्नः ममापि पुनः। कलत्रम् इति नपुंसकलिङ्गम्। आम् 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 मया एकश्लोकमध्ये एतद् अस्ति, दारा इति अस्ति। अहं सदा चिन्तयामि किमत्रम् एतद् बहुवचनं किमत्रं संस्कृतस्य एव वैशिष्ट्यं। केपि एतानि पदानि केपि न निर्मितवन्तः। अत एव तत्र पाणिनि तत्र सूत्रादिषु वदति, यथा जनाः यथा यथा भाषन्ते तथा तथा व्याकरणस्य निर्माणम् अभवत्। व्याकरणनिर्माणं श्रुत्वा जनाः सम्भाषणं न कुर्वन्ति। जनाः यथा भाषन्ते तदनुगुणं व्याकरणस्य निर्माणम् अभवत् इति वदति। अतः कलत्रम् अस्ति, दाराः सन्ति, कुत्रचित् पुल्लिङ्गप्रयोगः अस्ति, कुत्रचित् इदानीं शरीरम् इति अस्ति। अपि च संस्कृतस्य एव वैशिष्ट्यं, वयं तु अन्यभाषासु प्रायः अन्यभाषासु संस्कृतेतरभाषासु पुरुषाः पुल्लिङ्गं, महिलाः स्त्रीलिङ्गम्, अन्यत् सर्वं नपुंसकलिङ्गं। किन्तु संस्कृते तथा नास्ति। एवं लिङ्गभेदः अस्ति। बै प्राक्टिस् अभ्यासबलादेव तत्र लिङ्गज्ञानं अस्माभिः सम्पादनीयम्। एतत् पदं मल्टिपल् वैफ्स् रेफर् करोति वा नैव चेत् एकमेव वा इति मम सन्देहः। दाराः इति पत्नी इत्येव, पत्न्यः इति न। अयो सः कश्चन कस्मैचित् परिचयम् एताः मम दाराः इत्युक्ते एताः मम पत्न्यः इति न। अत्र स्त्रीलिङ्गम् एकमेव तत्र। किन्तु पदं मात्र बहुवचनं वा नित्यबहुवचनं वा? नित्यबहुवचनं तद् दाराः इत्येव। अपि च कलत्रं नित्य, तद् कलत्रं नपुंसकलिङ्गमेव। तदा अस्माकं प्रश्नः भवति, कलत्रमध्ये एषा महिला नपुंसकं कथं भवितुम् अर्हति इत्यपि प्रश्नः भवति। अतः एतत् सर्वमपि अमरकोशे भवन्तः सम्यक् ज्ञातुम् अर्हन्ति। अमरकोशं यदि पठ्यते, किञ्चित् कण्ठस्थीक्रियते, तदा स्पष्टं भवति। कायोदयः क्लीबपुंसि, कुत्रचित् एकैकपदं पुंसि अपि भवति, नपुंसके अपि भवति, कदाचित् स्त्रीलिङ्गे भवति। तत्र स्पष्टं कथयति एतत् पदम् अस्मिन् लिङ्गे इति। अस्तु, तर्हि भगिनी, मम ऊहा अस्ति तत्र बहुमानवशात् एव वदामः वयं बहुवचने रूपे। इत्युक्ते बहुमानं नाम बहु गौरवम् इति वा? गौरवं तद् किमर्थमिति किञ्चित् प्रकृतिप्रत्ययः कोशः द्रष्टव्यः। न बहु पत्न्याः कृते गौरवं दातव्यमेव खलु, नो चेत् गृहे स्थातुं न शक्यते। न महोदय, एवं विनोदार्थम् उक्तवती अहं, किन्तु तथा अस्ति न। तत्र वस्तुतः बहुवचनम् अस्ति। बहुमानम् इति न स्यात् इति चिन्तयामि। अस्तु, स्त्रीणामेव गौरवम् अस्ति। अस्तु, अद्यतनकक्षां वयं समापयामः। आगामि सप्ताहे पुनः मिलिष्यामः। धन्यवादः सर्वेभ्यः। बहु धन्यवादः महोदय। धन्यवादः भगिनी। धन्यवादः।